श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। अयि गिरिनन्दिनि नन्दितमेदिनि विश्वविनोदिनि नन्दनुते गिरिवरविन्द्यशिरोदिनि वासिनि विष्णुविलासिनि जिष्णुनुते भगवति गीसितिकण्डकुडुम्बिनि भूरि कुडुम्बिनि भूरि कृते जय जय गे महिषासुरमर्दिनि रम्यकबर्दिनि शैलसुते जय जय गे महिषासुरमर्दिनि रम्यकबर्दिनि शैलसुते। श्रीदेवी महात्म्यं दुर्गा सप्तशती। महिषासुर सैन्यवधो नाम द्वितीयोऽध्यायः। विनियोगः। अस्य श्रीमद्यमचरित्रस्य विष्णुर्ऋषिः श्रीमहालक्ष्मीर्देवता मुष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थे मध्यमचरित्रजपे विनियोगः। ध्यानम्। ॐ अक्षर परसुगतेषु कुलिसं भस्मं धनुकुण्डिकां दण्डं शक्तिमसिं च सर्मजलजं कण्डां सुराभाजनं शूलं पाशसुदर्शनै च तदतीं हस्तै प्रवालप्रभां सेवे सैरिप मर्दिनीमिह महालक्ष्मीं सरोस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूत् युद्धं पूर्णमब्धशतं पुरा महिषेऽसुराणामदिवे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिरिन्द्रो भून्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजो यथा वृद्धं दयोस्तत्वन् महिषासुरचेष्टितं त्रिदशा गतयामासुर्देवाभिभवविस्तरं सूर्येन्द्राग्न्यनीलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृता सर्वे तेन देवगणा भुवि विचरन्ति यदा मर्त्या महिषेन दुरात्मना एतत्त्वगतितं सर्वमरारिविशेष्टितं शरणं वप्रपन्ना स्मो वदस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां
वचांसि मधुसूदनः चकार गोपं सम्भुज्य भ्रुकुटीकुटिलाननौ ततोऽति गोपपूर्णस्य चक्रिणो वदनात्तदः निचक्राममहत्तेजो ब्रह्मण शङ्करस्य च अन्येषां चैव देवानां चक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छते अतीव तेजसः ज्वलन्तमिव पर्वतं तत्रुस्ते सुरास्तत्र ज्वाला व्याप्तदि गन्धरम् अतुलं तत्र तत्तेजसर्वदेव शरीरजम् एकस्तं तत्पूर्णारि व्याप्तलोकत्रयं त्विषा यदपूचाम्बवं तेजस्तेनाजायत तन्मुखं यां येन चाभवन् केशा भागवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैत्रेण चाभवत् वारुणेन च जङ्घोरु निदम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ ततङ्कुल्योर्गतेजसा वसूनां च कराङ्गुल्य कुबेरेण च नासिका. अडियेन् रामानुजदासन्. लोका समस्ता सुखिनो भवन्तु. सर्वे जना सुखिनो भवन्तु.